श्रीगुरुभ्यो नमः। हरिः ओम्। श्री सौन्दर्यलहरी। ओं गजाननं भूतगणादिसेवितं कवित्तजम्बूफलचारुभक्षितम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजं। गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरुवे नमः। भूमोस्खलितपादानां भूमिरेवावलम्बनं त्वयि जात अपराधानां त्वमेव शरणं शिवे। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अदश्वाम् आराध्यां हरिहर विरञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमहृतपुण्यः प्रभवति। धनीयां शम्भांशुं दवचरणभङ्गेरुहभवं विरञ्चिके सञ्चिन्वन् विरचयति लोकानविकलं वहत्येनं शौरिये कथमपि सहस्रेण शिरसां हरः संशोत्यैनं भजति भसितो दूलन विधिम्। अविद्यानाम् अन्तस्तिमिरमिहिर द्वीपनगरी जडानां चैतन्यस्तबक मकरन्द श्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलतौ निमग्नानां दंशारः मुररिपुवरहस्य भवति। त्वदन्यः पाणिभ्याम् अभयवरदो दैवतः नः त्वमेका नैवासि प्रकटित वराभीत्यभिनय भयात्रादुं तादुं फलमभि च वाञ्छाशमधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरेस्त्वाम् आराध्यां प्रणतजनसौभाग्यजननी पुराणारि भूत्वा पुररिपुमभि शोभमनयतु स्मरोऽपि त्वां नत्वा हृदिनयन लेखेन वपुषा मुनीनाम् अप्यन्तः प्रभवति मोहाय महता। धनुर्पौष्पं मौर्वी मधुकरमयी पञ्चविशिखा वसन्तः सामन्दो मलयमरुदायो धनरथः ददाप्येक सर्वां हिमगिरिषुते कामभिकृपाम् अपाङ्गाते लब्ध्वा जगति तमनङ्गो विजयते। वनत्काञ्चीधाम करिकलपकुम्भस्तननता परीक्षिणा मध्ये परिणदशरच्चन्द्रवदना धनुर्बाणान् पाशं शृणिमभि तथा न करतलै पुरस्तास्तां नः पुरमधितुराहु पुरुषिका। शुदा सिन्धोर्मध्ये सुरविडबिवाडे परिवृते मने द्वीपे नीपो भवनवदी चिन्तामणिगृहे शिवाकारे मञ्जे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्यः कतिचन चितानन्दलहरीं।
महिमूलाधारेः कमपि मणिपूरेः कुतवहं स्थितं स्वातिष्ठाने हृदि मरुदमाकाशमुपरि मनोभिप्रूमध्ये सकलमभिभीत्वा कुलपदं सहस्रारे पद्मे शकरखसिपत्या विहरसे सुधाधारासारै चरणयुगलम् अन्तर्विगलितै प्रपञ्चं सिञ्चन्ति पुनरभिरसां नायमहसः अवाप्याश्वां भूमिं भुजगनिभमत्युष्टवलयं स्वमात्मानं कृत्वा स्वभिषिकुलकुण्डे कुहरिणी।